मम नाम डॉक्टर सत्यकाम आर्यः। अहं ध्वन्यालोककारेण ध्वन्यालोके प्रतिपादितं प्रतीयमानस्वरूपं प्रतिपादयामि। ध्वनिकारः प्रथमायां कारिकायां मङ्गलम् आचरति। तदनन्तरं तत्र ये वादाः सन्ति त्रयः, तेषां संक्षिप्ततया कारिकायां स्वरूपं विधाय वृत्तौ विस्तृततया तेषां वादानां विवरणं करोति। ते च वादाः सन्ति अभाववादः, भाक्तवादः, अलक्षणीयतावादश्च। तर्हि एतेषां वादानाम् अभिप्रायं स्ववचनैः उक्ता ध्वनिकारः पुनः स्वाभिप्रायमपि प्रकटयति यत् सहृदया मनः प्रीतये तस्य ध्वनेः स्वरूपं वयं ब्रूमः। यतोहि ध्वनेः पूर्वमपि विद्यमानता आसीत्, अत एव तेनापि उक्तमस्ति यः समाम्नात पूर्वः। यः ध्वनिः पूर्वमपि समाम्नातः वर्तते, किन्तु तस्य स्वरूपम् अधुना पर्यन्तं न निर्णीतं वर्तते। अत एव अहं तस्य ध्वनेः स्वरूपं विधातुम् अत्र प्रयते। तदर्थमेव तत्र तेन सर्वप्रथमम् उक्तं तत्र ध्वनेरेव लक्षयितुम् आरब्धस्य भूमिका रचयितुम् इदम् उच्यते। ध्वनेः स्वरूपं कथनात् प्राक् सः भूमिकां रचयति। भूमिका भूमिरिव भूमिका। यथा कस्यचित् भवनस्य, अपूर्वस्य भवनस्य, अविद्यमानस्य भवनस्य निर्माणं कर्तव्यं वर्तते। निर्मातुं यदि वयम् इच्छामः तर्हि तत्र सर्वप्रथमं भूमिः विरच्यते। एवमेव अत्रापि सर्वप्रथमं भूमेः निर्माणं ध्वनिकारः करोति। का च सा अत्र भूमिः वर्तते? तर्हि निर्विवादसिद्धवाच्याभिधानं भूमिः। तर्हि निर्विवादसिद्धः यः वाच्यः तस्य अभिधानमेव अत्र भूमिः वर्तते। अस्याम् एव भूमौ अस्यैव आश्रयम् आदाय सः ध्वनेः अथवा प्रतीयमानस्य सः स्वरूपम् अत्र विधास्यति। यतोहि प्रतीयमान यः अर्थः वर्तते सः निर्विवादतया सिद्धः न वर्तते। तत्र बहवः विवादाः सन्ति, यथा ध्वनिकारेण द्वितीयायां कारिकायां प्रतिपादितमेव। तर्हि तस्य भूमिका कथम् अनेन आचार्येण रच्यते? तर्हि तत्र एका कारिका वर्तते, यो अर्थः सहृदयश्लाघ्यः काव्यात्मेति व्यवस्थितः वाच्यप्रतीयमानाख्यौ तस्य भेदौ उभौ स्मृतम्। यः सहृदयश्लाघ्यः काव्यात्मा इति व्यवस्थितः अर्थः तस्य अर्थस्य वाच्यप्रतीयमानाख्यौ उभौ भेदौ स्मृतौ। तर्हि यः अर्थः सहृदयै श्लाघ्यः वर्तते, सहृदयजनाः अपि यम् अर्थं प्रशंसन्ति, तादृशः अर्थः। यतोहि अर्थमात्रेण न हि अर्थमात्रेण काव्यव्यपदेशः, लौकिकवैदिकेषु तद् अभावात्, तस्य अभावात् केवलम् अर्थमात्रेण काव्यव्यपदेशः न भवति। तर्हि यः सहृदयश्लाघ्यः वर्तते, काव्यस्य आत्मारूपेण यस्य व्यवस्था कृता वर्तते, तस्य तादृशस्य अर्थस्य वाच्य एकः, प्रतीयमानश्च द्वितीयः। एतौ उभौ अपि भेदौ स्मृतौ। स्मृतौ इत्यनेन कथितपूर्वस्य ग्रहणं भविष्यति। स्मृतौ इति यः समाम्नात पूर्वः। तर्हि यः
पूर्वमपि समाम्नातः सम्यक्तया असमान्तात् मनातः प्रकटितः इति। तर्हि तादृशस्य, यतोहि तत्र किं स्मृतं वर्तते, तर्हि तत्र स्मृतं वर्तते शब्दार्थशरीरं तावत् काव्यम्, अथवा शब्दार्थशरीरं काव्यम् इति। तत्र विद्यमानः यः शब्दः वर्तते सः सर्वजनसंवेद्यः वर्तते स्थूलत्वात्, यतोहि तस्य स्वरूपं स्थूलं भवति। तर्हि सर्वे जनाः तं स्वरूपं ज्ञातुं शक्नुवन्ति, किन्तु यः अर्थः तत्र वर्तते तस्य अर्थस्य स्वरूपं सर्वे जनाः न ज्ञातुं शक्नुवन्ति, सर्वजनसंवेद्यः अर्थः न भवति। तर्हि तादृशस्य अर्थस्य, यतोहि न हि अर्थमात्रेण शब्दार्थयोः काव्यव्यपदेशः भवति, तत्र किञ्चित् वैशिष्ट्यं स्यात्। तच्च वैशिष्ट्यं वर्तते प्रतीयमान, यतोहि अर्थस्य द्वौ भेदौ अत्र ध्वनिकारेण कृतौ वर्तेते। एकः वाच्यः, द्वितीयः प्रतीयमानश्च। तत्र केषाञ्चित् मनसि एषा शङ्का जायते यत् अर्थस्तु समानः एव वर्तते, तर्हि तत्र तुल्यरूपे अर्थे अपि कथम् एकस्मिन् अर्थे सहृदयजनाः आसक्ताः भवन्ति, तस्य च काव्यात्मरूपेण स्थितिः वर्तते, एकस्य च न वर्तते। तर्हि तत्र उत्तरम् इदमेव यत् तस्मिन् अर्थे कश्चन विशेषः वर्तते, स च विशेषः प्रतीयमान इत्यांशः तत्र विशेषः वर्तते। स एव अंश, तस्य अंशस्यैव तत्र विद्यमानत्वात्, तस्मिन् अर्थे विद्यमानत्वात् सहृदयजनाः तं प्रशंसन्ति, तथा च तमेव अर्थं काव्यात्मरूपेण प्रतिपादयन्ति। तथा वाच्यः अर्थः काव्ये आत्मारूपेण न प्रतिपादितः वर्तते। अत एव अभिनवगुप्तेन अपि लोचनटीकायाम् उक्तं वर्तते, सः एकेव अर्थः द्विशाखतया विवेकिभिः विभागबुद्ध्या विभज्यते। यथा एकस्य वृक्षस्यैव द्वे शाखे भवतः, तथैव एकस्यैव अर्थस्य द्वे अर्थे, द्वौ अर्थौ तत्र निर्गतौ वर्तेते, एकः वाच्यः अपरः प्रतीयमानश्च। तस्य विशेषणद्वारा हेतुम् अभिधाय अपोद्धारदृशा तस्य द्वौ भेदौ अंशौ इत्युक्तम्, न तु द्वावेव आत्मानौ काव्यस्य इति। एवं रूपेण आत्मारूपेण उभयोः गणना न वर्तते, एकस्यैव आत्मारूपेण स च प्रतीयमानार्थः वर्तते। प्रतीयमानार्थः एव आत्मारूपेण ध्वनिकारेण तत्र स्वीकृतं वर्तते। तर्हि एवं रूपेण तस्य अर्थस्य द्वौ भेदौ स्तः, वाच्यः प्रतीयमानश्च। पुनः अग्रिमकारिकायां ध्वन्या लोककारः तस्यैव प्रतीयमानस्य स्वरूपम् अभिदधाति। कः कीदृशः प्रतीयमानार्थः भवति, तस्य स्वरूपं किं च भवति, सः चतुर्थ्या कारिकया प्रतिपादयति। प्रतीयमानं पुनरन्यदेव वस्त्वस्ति वाणीषु महाकवीनां, यत्तत्प्रसिद्धावयवातिरिक्तं विभाति लावण्यमिवाङ्गनासु। एतस्यां कारिकायां ध्वनिकारेण प्रतीयमानस्वरूपं प्रतिपादितं वर्तते। अस्य अन्वयः एवं भवति यत् महाकवीनां वाणीषु प्रतीयमानं पुनः अन्यदेव वस्तु अस्ति, यत् तत् प्रसिद्धावयवातिरिक्तं
अंगनासु लावण्यमिव विभाति। तर्हि अस्यार्थः वर्तते यत् महाकवीनां वाणीषु, तर्हि महाकवि व्यपदेश्याः के भवन्ति? तर्हि तत्र उच्यते प्रतीयमान अनुप्राणित काव्य निर्माण निपुण प्रतिभाभाजनत्वेन एव महाकवित्व व्यपदेशः भवति। अर्थात यत्र प्रतीयमानेन अनुप्राणितः काव्य निर्माण निपुणा प्रतिभा भवति, अन्यच्च तस्याः प्रतिभायाः यत् भाजनत्वं भवति, तर्हि तादृशः जनः एव महाकवित्व व्यपदेशः भवति। तर्हि तादृश महाकवीनां वाणीषु प्रतीयमानं पुनः, पुनः शब्दस्य अर्थः भवति वाच्यात् विशेष द्योतकः। यथा वाच्यार्थः भवति तद्वदेव प्रतीयमानार्थः न भवति, तस्मात् वाच्यार्थात् तत्र किमपि वैशिष्ट्यं भवति। तर्हि पुनः वाच्याद् विशेषद्योतकः अन्यदेव वाच्याद् भिन्नः एव वर्तते, वस्तु वर्तते, समानः वस्तु न भवति प्रतीयमानार्थः। यथा वाच्यार्थः भवति तथैव प्रतीयमानार्थः न भवति, अपि तु तत्र कश्चन भेदः भवति। यत् अन्यदेव वस्तु तत् सहृदय सुप्रसिद्धं, सहृदयेषु प्रसिद्धं वर्तते। तत् सहृदये ये जनाः सन्ति, काव्यवासना परिपक्व बुद्धिः सहृदयः उच्यते, तर्हि तादृश जनेषु तद् वस्तु प्रसिद्धं वर्तते। तर्हि यत् तत् प्रसिद्ध अवयव अतिरिक्तं, प्रसिद्धः अवयवाः के सन्ति? प्रसिद्धः काव्यस्य अवयवाः सन्ति अलङ्कारः, रीतयः, अलङ्काराः, रीतयः, संघटना इत्यादयः अंशाः ये प्रसिद्धाः सन्ति, तेभ्यः प्रसिद्धेभ्यः प्रतीतेभ्यः अवयवेभ्यः अतिरिक्तं, तर्हि ये अवयवाः तु सन्ति एव, एतैः अवयवैः भिन्नं यद् वस्तु वर्तते तदेव वस्तु प्रतीयमानम् इति पदेन उच्यते। तर्हि तद्वस्तु कथं वर्तते? यथा अङ्गनासु लावण्यं विभाति। अङ्गनाः स्त्रियः उच्यन्ते, ते अलङ्कारं कुर्वन्ति, सौन्दर्यमपि तत्र वर्तते, किन्तु तेभ्यः प्रसिद्धेभ्यः अवयवेभ्यः अलङ्कारेभ्यश्च पृथक् एव तत्र लावण्यं भवति। लावण्यं नाम किं भवति? लावण्यं नाम अवयवसंस्थान अभिव्यङ्ग्यम् अवयवव्यतिरिक्तं धर्मान्तरमेव भवति। तर्हि अवयवसंस्थान अभिव्यङ्ग्य, अवयवसंस्थानेभ्यः तत् अभिव्यक्तं भवति, किन्तु अवयवसंस्थानानि एव तद्वस्तु न भवति, अवयवसंस्थानमेव तद्वस्तु न भवति, अपि तु तस्मात् भिन्नं भवति। अवयवव्यतिरिक्तं धर्मान्तरमेव तद्वस्तु भवति, तदेव वस्तु न भवति। अवयवाः एव तद्वस्तु न भवति, तस्मात् भिन्नं वस्तु तद्वर्तते। यथा लोचनटीकायाम् अभिनवगुप्तेन उक्तं वर्तते, न च अवयवानामेव निर्दोषता लावण्यं, न चापि भूषो योग वा लावण्यम्, अपि तु अतथा भूतायामपि कस्याश्चित् लावण्य मृतचन्द्रिकेयमिति सहृदयानां व्यवहारात्। एतत् सर्वं न भवति, परन्तु इयं चन्द्रिका इव, अमृतचन्द्रिका इव वर्तते। एतादृश सहृदयव्यवहारादेव जायते यद् अलङ्कारेभ्यः अवयवेभ्यः पृथक् लावण्यं भवति इति। पुनः
तस्य प्रतीयमानस्य एव द्वौ भेदौ वर्तेते। तत्र प्रथमः भेदः लौकिकः, अपरश्च भेदः काव्यव्यापारैकगोचरः वर्तते। तर्हि यः लौकिकः वर्तते सः स्वशब्दवाच्यतां कदाचित् अधिसेते। स च विधिनिषेधादि भेदेन अनेकविधः भवितुं शक्नोति। पुनः सः लौकिकः अपि द्विविधः भवति। एकः वस्तुध्वनिरूपः, अपरश्च अलङ्कारध्वनिरूपः। यः अलङ्कारध्वनिरूपः भवति सः कदाचित् पूर्वं कुत्रापि वाक्यार्थे अलङ्कारभावम् उपमादिरूपतया अस्माभिः पूर्वम् अनुभूतं स्यात्, किन्तु इदानीं तु अनलङ्काररूपः एव अन्यत्र प्रधानतया तस्य प्रतीतिः भवति। यदा अभिधारूपेण अलङ्कारः प्रतीयते तर्हि तस्य ध्वनिमध्ये प्रधानता न भवति, यदा अर्थः ध्वनितः भवति। किन्तु यदा ध्वनिरूपः भवति तर्हि तस्य गुणीभावः न भवति, अपि तु प्रधानभावः तत्र आगच्छति। सः अलङ्काररूपः न भवति, तत्र अलङ्कार्यरूपः, सः अलङ्कारध्वनौ अलङ्कार्यरूपः भवति। किन्तु तथापि सः पूर्वप्रत्यभिज्ञानबलात् अलङ्कारध्वनि इति व्यपदिश्यते। यथा ब्राह्मणश्रवणन्यायेन, यथा ब्राह्मणश्रवणन्यायः भवति तद्वदेव तस्य प्रतीतिः भवति। पुनः यः रसध्वनिः भवति, रसध्वनिः कदापि स्वशब्दवाच्यः न भवति, न च सः लौकिकव्यवहारः पतितः भवति। स तु केवलं विभावादिरूपेण व्यापारेण एव एकगोचरः भवति। काव्यव्यापारैकगोचरः, काव्यस्य व्यापारः विभावादि भवति, तेन व्यापारेण एव तस्य ध्वनेः गोचरता भवति। तर्हि एवं रूपेण ध्वनिकारेण काव्यस्य यत् प्रतीयमानस्वरूपं वर्तते, काव्ये यत् प्रतीयमानं वर्तते तस्य प्रतीयमानस्य स्वरूपम् एवं कथितं वर्तते। अत्र भट्टनायकस्य एकः आक्षेपः वर्तते, अंशत्वं न रूपता। अयं यः आक्षेपः आगतः सः आगतः यत् वस्तुरूपः अलङ्काररूपश्च आत्मारूपेण न स्वीकृतः वर्तते। एते त्रयः ध्वने एव अंशाः सन्ति, किन्तु आत्मारूपेण तु केवलं रसध्वनेः एव स्वीकारः वर्तते। एतेषां किमर्थं न वर्तते? तर्हि अस्य समाधानम् अभिनवगुप्तेन लोचनटीकायाम् एवं प्रतिपादितं वर्तते यत् वाच्ययोः वस्त्वलङ्कारयोः इव ध्वन्यमानयोरपि तयोः विभावादिरूपत्वेन कस्यचित् रसस्य व्यञ्जकतया पर्यवसानात् रसध्वनिविश्रान्तत्वमेव इत्यर्थः। तर्हि कस्यचित् रसस्य विभावादिरूपत्वेन वस्तुः अलङ्कारश्च यथा ध्वन्यमानौ भवतः, तर्हि ध्वन्यमाने सति अपि ते कस्यचित् रसस्य विभावादिरूपत्वेन एव तस्य प्रतीतिः भवति। रसस्य व्यञ्जकतया पर्यवसनात् रसध्वनौ एव तस्य अन्तर्भावः भवति। अतः रसध्वनि एव अन्ततया आत्मारूपेण स्वीकृतः वर्तते। एते द्वावपि अंशौ ततः प्रागेव वर्तेते। तस्यैव ध्वनेः अंशभूतौ एतौ स्तः, रसध्वनेः अंशभूतौ एतौ स्तः। अतः एतौ आत्मारूपेण न स्वीकृतौ वर्तते। अत्र त्रयाणां कृते एकं सामान्यलक्षणं वाच्यसामर्थ्याक्षिप्तत्वम् इति कृतं वर्तते। वस्तुध्वनि अपि वाच्यसामर्थ्येन आक्षिप्तं भवति, अलङ्कारध्वनि अपि वाच्यसामर्थ्येन एव आक्षिप्तं भवति। तर्हि
तथा यदि वयं पश्यामस्तु ध्वननं तु शब्दस्य एव व्यापारः भवति। तथापि अर्थसामर्थ्यस्य सहकारित्वात् सर्वत्र अनपायात् वाच्यसामर्थ्य आक्षिप्तत्वम्। अर्थस्तु सर्वत्र एव अपृथक् रूपेण एव भवति। यत्र शब्दः तत्र अर्थः। तर्हि अर्थस्तु शब्दात् अपृथक्भूतः एव भवति। तस्मात् वाच्यसामर्थ्याक्षिप्तत्वम् इति त्रयाणाम् एव सामान्यलक्षणं भवति। शब्दशक्ति मूल अनुरणन व्यङ्गे अपि अर्थसामर्थ्यादेव प्रतीयमान अवगति। शब्दशक्तिः केवलम् अर्थसामर्थ्योपकारिणी इति भावः। तर्हि सर्वत्रापि अर्थस्य सहकारित्वं वर्तते एव। अत एव काव्यप्रकाशे अपि उक्तं वर्तते, शब्दबौद्ध्यो व्यनक्त्यर्थः शब्दोऽप्यर्थान्तरश्रयः अर्थस्य व्यञ्जकत्वैः तत्शब्दस्य सहकारिता। एवं रूपेण यदा अर्थः प्रधानतया व्यञ्जकः भवति तदा शब्दस्य सहकारिता भवति। यदा शब्दः प्रधानतया व्यञ्जकः भवति तदा अर्थस्य सहकारिता तत्र भवत्येव। अतः उभय सर्वेषां कृते वाच्यसामर्थ्याक्षिप्तत्वम् इति सामान्यं लक्षणं विहितं वर्तते। तर्हि पुनः विधिनिषेधादिरूपेण ध्वनिकारेण तस्य बहवः भेदाः तत्र प्रदर्शिताः वर्तते। यद् वस्तुध्वनि अपि वाच्यात् भिन्नः एव वर्तते। यथा ब्रह्मधार्मिकविश्रब्द स शुनकोद्यमारितस्तेन गोदावरी कच्छकुञ्ज निवासिना। अत्र भ्रम इति विधिः अस्ति, किन्तु प्रतीयमाने निषेधरूपः अर्थः प्रतीयते। एवं रूपेण प्रतीयमानस्य स्वरूपम् अत्र ध्वनिकारेण प्रतिपादितं वर्तते। स एव काव्यस्य आत्मा भवति इत्युक्त्वा विरमामि। धन्यवादः।